कालभैरवाष्टकं देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिबृन्दवन्दितं दिगम्बरं काशिकापुरादिनादकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्धदायकं त्रिलोचनम् कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनादकालभैरवं भजे शूलटङ्कपासदण्डपानिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनादकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्त चारु विग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं निक्वनन्मनोज्ञ हेमकिङ्किनीलसत्कटिं काशिका पुराधिनादकालभैरवं भजे धर्मसेतुपालकं त्वधर्म कर्मपाशमोचकं सुसर्मदायकं विभुं स्वर्णवर्णकेशपाशशोभिताङ्गमण्डलं काशिकापुराधिनादकालभैरवं पुराधिनादकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदप्पनाशनं करालदंष्टभीषणं काशिकापुराधिनादकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रनाशनम् अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनादकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासिलोकपुण्यपापशोधकं का विभुं नीतिमार्गकोविदं पुरातनं जगत्प्रभुं కాశికాధి కాలభైరవం భజే కాలభైరవాష్టకం పఠంతి ఏ మనోహరం జ్ఞానముక్తి సాధనం విచిత్ర జ్ఞానముక్తిసాధనం విచిత్రపుణ్యవర్దనం శోకమోహదైన్యోభకోపతాపనాశనం తే ప్రయాంతి ప్రయావాి సన్నిధం ధ్రువం శ్రీ ఆదిశంకరాచార్య కాలభైరవాష్టకం సంపూర్ణం కాలభైరవాష్టకం देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिबृन्दवन्दितं दिगम्बरं काशिकापुरादिनादकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्धदायकं त्रिलोचनम् कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनादकालभैरवं भजे शूलटङ्कपासदण्डपानिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनादकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्त चारु विग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं निक्वनन्मनोज्ञ हेम किङ्कि नील भजे धर्मसेतुपालकं सेतुपालकं कर्मपाशमोचकं सुसर्मदायकं विभुं स्वर्णवर्णकेशपाशोभिताङ्गमण्डलं काशिकापुराधिनादकालभैरवं पुराधिनादकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदप्पनाशनं करालदंष्टभीषणं काशिकापुराधिनादकालभैरवं भजे अट्टहास भिन्न पद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रनाशनम् अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनादकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासिलोकपुण्यपापशोधकं का विभुं नीतिमार्गकोविदं पुरातनं जगत्प्रभुं काशिकापुराधिनादकालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधं ध्रुवम् इति श्री कालभैरवाष्टकं सम्पूर्णम् कालभैरवाष्टकम् देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिबृन्दवन्दितं दिगम्बरं काशिकापुरादिनादकालभैरवं भजे భానుకోటి భాస్వరం భవాబ్ది భవాబ్దితారరం నీలకంఠమీప్సితర్ధదాయకం త్రిలోచనం కాళకాలమంబుజాక్షమక్ష శూలమక్షరం కాశీకాపురాధి నాదకాళభైరవం భజే శూల టంకపాసదండ పానీమాదిం శ్యామకాయమాదిదేవమక్షరం నిరామయం भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनादकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं निक्वनन्मनोज्ञ हेमकिङ्किनीलसत्कटिं काशिका पुराधिनादकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुसर्मदायकं विभुं स्वर्णवर्णकेशपाश काशिकापुराधिनादकालभैरवं भजे रत्नपादुकाप्रभाभि रामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं मृत्युदप्पनाशनं करालदंष्टभीषणं काशिकापुराधिनादकाल भैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रनाशनम् अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनादकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकम् काशीवासिलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्प्रभुं काशिका पुराधिनादकालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधं ध्रुवम् ఇది శ్రీ ఆదిశంకరాచార్య విరిచిత కాళభైరవాష్టకం సంపూర్ణం